ॐ अथ प्रज्ञावर्धनस्तोत्रम्। अस्य श्रीप्रज्ञावर्धनस्तोत्रस्य भगवान् शिवऋषिः अनुष्टुप् स्कन्धकुमारो देवता। प्रज्ञासिद्ध्यर्थं जपे विनियोगः योगेश्वरो महासेनः कार्तिकीयोऽग्निनन्दनः स्कन्धः कुमारासेनानिः। स्वामी शङ्करशम्भवः गाङ्गेयस्ताम्रचूडश्च ब्रह्मचारी शिखिध्वजः तारिकारिरुमापुत्रः क्रौञ्चारिश्च षडाननः शब्दब्रह्मसमूहश्च सिद्धः सारस्वतो गुहा। सनत्कुमारो भगवान् भोगमोक्षप्रदः प्रभु। ॐ सर्वजन्मगणाधीश पूर्वजो मुक्तिमार्गकृत सर्वागमप्रणीता च वाञ्छितार्थप्रदर्शकः। अष्टाविंशतिनामानि मदीयानीति यः पठेत् प्रत्यूषे श्रद्धया युक्तो मूको वाचस्पतिर्भवेत्। महामन्त्रमयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्यविचारणा। पुष्यनक्षत्र आरभ्य पुनः पुष्ये समाप्य च अश्वस्थमूले प्रतिदिनं 10 वारं तु सम्पठेत्। 27 दिनैरेकं पुरश्चरणकं भवेत्। इति प्रज्ञावर्धनस्तोत्रसम्पूर्णम्।